श्रीगुरुभ्यो नमः। हरिः ओम्। गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सेदसादनम्। ॐ नमो भगवते रुद्राय। नमस्ते रुद्रमन्यव उतोत इषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः। यात इषुः शिवतमा शिवम् बभूव ते धनुः। शिवा शरव्या यातवतया नो रुद्रमृडया। या ते रुद्रशिवा तनूरघोरा पापकाशिनी। तया नस्तनताम् कुरु माहिकम् शिवेन वचसा चाच्छा वदामसि। यथा नः सर्वमिज्जगदयक्ष्मकुम् सुमना असत्। अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक्। अहेगश्च सर्वाञ्जम्भयन् सर्वाश्च यातु धान्यः। असौ यस्ताम्रो कुरु माहिकम् शिवेन वचसा चाच्छा वदामसि। यथा नः सर्वमिज्जगदयक्ष्मकुम् सुमना असत्। अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक्। अहेगश्च सर्वाञ्जम्भयन् सर्वाश्च यातु महाप्राणदीपम् शिवम् शिवम् महुङ्काररूपम् शिवम् शिवम् महासूर्यचन्द्राग्निनेत्रम् पवित्रम् महागाढतिमिरान्तकम् सौरगात्रम् महाकान्तिबीजम् महादिव्यतेजम् भवानी समेतम् भजे मञ्जुनाथम्। ॐ नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च भवहराय च महाप्राणदीपम् शिवम् शिवम् भजे मञ्जुनाथम् शिवम् शिवम् अद्वैतभास्करम् अर्धनारीश्वरम् त्रिदश हृदयङ्गमम् चतुर्दधि सङ्गमम् पञ्चभूतात्मकम् षट्शत्रुनाशकम् सप्तस्वरेश्वरम् अष्टसिद्धीश्वरम् नवरसमनोहरम् दशदिशासु विमलम् एकादशोज्ज्वलम् मेकनाथेश्वरम् प्रस्तुतिवशङ्करम् प्रणतजनकिङ्करम् दुर्जनभयङ्करम् सज्जनशुभङ्करम् प्राणिभवतारकम् प्रकृतिहितकारकम् भुवनभव्यभवनायकम् भाग्यात्मकम् रक्षकम् ईशम् सुरेशम् ऋषेशम् परेशम् नटेशम् गौरीशम् गणेशम् भूतेशम् महामधुर पञ्चाक्षरी मन्त्रमार्चम् महाहर्षवर्ष प्रवर्षौ सुशीर्षौ। नमो हराय च स्मरहराय च पुरहराय च रुद्राय च भद्राय च इन्द्राय च नित्याय च निर्निद्राय च महाप्राणदीपम् शिवम् शिवम् भजे मञ्जुनाथम् शिवम् शिवम् दं दं दडं दं दडं दं दडं दं दढक्कादिनादनवताण्डवाडम्बरम् तद्दिम्मि तगदिम्मि दिद्दिम्मि दिमि दिम्मि सङ्गीत साहित्य सुमकमलबम्बरम् ओङ्कार ह्रीङ्कार श्रीङ्कार ऐङ्कार मन्त्रबीजाक्षरम् मञ्जुनाथेश्वरम् ऋग्वेदमाद्यम् यजुर्वेद
वेद्यं सामप्रगीतम् अथर्व प्रभातम् पुराणेतिहास प्रसिद्धम् विशुद्धम् प्रपञ्चैकसूत्रम् विरुद्धम् सुसिद्धम् नकारम् मकारम् सिकारम् बकारम् यकारम् निराकार साकार सारम् महाकालकालम् महानीलकण्ठम् महानन्दनन्दम् महाट्टाटहासम् जटाजूटरङ्गैकगङ्गा सुचित्रम् ज्वलद्भुग्रनेत्रम् सुमित्रम् सुगोत्रम् महाकाशभासम् महाभानुलिङ्गम् महाभद्रुवर्णम् सुवर्णम् प्रवर्णम् सौराष्ट्रसुन्दरम् सौमनाथेश्वरम् श्रीशैलमन्दिरम् श्रीमल्लिकार्जुनम् उज्जयिनिपुरमहाकाळेश्वरम् वैद्यनाथेश्वरम् महाभीमेश्वरम् अमरलिङ्गेश्वरम् रामलिङ्गेश्वरम् काशीविश्वेश्वरम् परम् कृष्णेश्वरम् त्र्यम्बकाधीश्वरम् नागलिङ्गेश्वरम् श्रीकेदारलिङ्गेश्वरम् लिङ्गात्मकम् ज्योतिलिङ्गात्मकम् वायुलिङ्गात्मकम् आत्मलिङ्गात्मकम् अखिललिङ्गात्मकम् अग्निसोमात्मकम् अनादिम् अमेयम् अजेयम् अचिन्त्यम् अमोघम् अपूर्वम् अनन्तम् अखण्डम् अनादिम् अमेयम् अजेयम् अचिन्त्यम् अमोघम् अपूर्वम् अनन्तम् अखण्डम् धर्मस्थलक्षेत्रवरपरम् ज्योतिम् धर्मस्थलक्षेत्रवरपरम् ज्योतिम् धर्मस्थलक्षेत्रवरपरम् ज्योतिम् नमः सोमाय च सौम्याय च भव्याय च भाग्याय च शान्ताय च शौर्याय च योगाय च भोगाय च कालाय च कान्ताय च रम्याय च गम्याय च ईशाय च श्रीशाय च शर्वाय च सर्वाय च नमः सोमाय च सौम्याय च भव्याय च भाग्याय च शान्ताय च स्वागतं कृष्णा स्वागतं कृष्णा कृष्णा स्वागतं कृष्णा शरणागतं कृष्णा इह स्वागतं कृष्णा शरणागतं कृष्णा स्वागतं कृष्णा शरणागतं कृष्णा मधुरापुरी सदन मृदुवदन मधुसूदन इह स्वागतं कृष्णा शरणागतं कृष्णा मधुरापुरी सदन मृदुवदन मधुसूदन इह स्वागतं कृष्णा शरणागतं कृष्णा मधुरापुरी सदना मृदुवदना मधुसूदन इह स्वागतं कृष्णा शरणागतं कृष्णा मधुरापुरी सदना मृदुवदना मधुसूदन इह स्वागतं कृष्णा कृष्णा
भोगधाप्त सुलभा सुपुष्पगन्धकळभा भोगदाप्त सुलभा सुपुष्पगन्धकळभा भोगधाप्त सुलभा सुपुष्पगन्धकळभा भोगधाप्त सुलभा सुपुष्पगन्धकळभा कस्तूरि तिलक महिपा मम कान्त नन्द गोपकन्द स्वागतं कृष्णा भोगधाप्त सुलभा सुपुष्पगन्धकळभा कस्तूरि तिलक महिपा मम कान्त नन्द गोपकन्द स्वागतं कृष्णा शरणागतं कृष्णा स्वागतं कृष्णा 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 मुष्टिकासुर चाणूर मल्ल मल्ल विशारद मधुसूदन मुष्टिकासुर चाणूर मल्ल मल्ल विशारद मधुसूदन मुष्टिकासुर चाणूर मल्ल मल्ल विशारद कुवलय पीठ मर्दन कालिंग नर्तन गोकुल रक्षण सकल सुलक्षण देव मर्दन कालिंग नर्तन गोकुल रक्षण सकल सुलक्षण देव शिष्ट जनपाल संकल्प कल्प कल्प शतकोटि असम पराभव शिष्ट जनपाल संकल्प कल्प कल्प शतकोटि असम पराभव धीर मुनि जन विहार मदन सुकुमार दैत्य संहार देव धीर मुनि जन विहार मदन सुकुमार दैत्य संहार देव मधुर मधुर हृदि साहस साहस व्रज युवती जनमानस पूजित मधुर मधुर हृदि साहस साहस व्रज युवती जनमानस पूजित सा दप गरि पगरि सदस सरिग पद स दप गरि पगरि सदस ससरि रि ग पद स स दप प गरि